एक पाठकुच्छि दादोशज्योतिर्लिङ्गस्तोत्रं सौराष्ट्रो देशे विषदेहोतिरम्ये ज्यतिर्मयं चन्द्रकालावतं सम भक्तिप्रदानाय कृपावर्तीनं समानातं प्रपद्ये श्रीशैलश्रिङ्गे विभुधातिसङ्गे तुलधृतुङ्गेहोऽपि मुदा वसन्तं मार्जुनमल्लिक पूर्वमेकं नमामि संसारसमुद्रसेतुम् अवन्तिकायं विहितावतारं मुक्तिप्रदानाय च सज्जनानाम् अकालमृत्युः परिरक्षणार्थं वन्दे महाकालमहासुरेश्वरं कबेरिकनर्मदायः कवित्रे समागमे सज्जन तरुणाय सदैव मन्धत्रिपुरे वसन्तं ओङ्कारमीशं शिवमेकमीरे पूर्वोत्तरे प्रज्ज्वलिका निधाने सदा वसन्तं गिरिजा समेतं पादपद्मं श्रीवैद्यनाथं तमहं नमामि यं का समाज निषेपमाणं शीतशनैश्च सदैव भीमादिपदप्रसिद्धं त्वं शङ्करं भक्तिहीतं नमामि योगे निबद्ध सेतुं विशिखैरशङ्खैः श्रीरामचन्द्रेण समर्पितं तं रामेश्वरत्यं नित्यं नमामि यं मे सदङ्गेन करोहती मे। विभूषितङ्गं विधिधैष्य भव वै मद्भक्तिमुक्तिप्रदमीषमेकं श्रीनागनाथं शरणं प्रपद्ये सानन्दामानन्दवने वसन्तं आनन्दकन्दं हतो पापो वृन्दं परानसिनाथमनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये षजद्रिशिष्ये विमले वसन्तं गोदावरीतीरे पवित्रदेशे जड्दर्शनात् पातकमाशुनासं प्रयातितं त्रयम्बकमिशमीरे महाद्रिपर्श्वे च रमन्तं सम्पूज्यमाणं सततं मुनीन्द्रैः सुरासुरैयक् মহোর গর্দৈ কেদারমী সং শিব মেকমিরে হিলাপুয়েরো ব্রহ্ম বিশালকে হস্মিন সুমুল্য سنت চ জগৎ বারেণ্যম বন্দে মহोदर তব স্বভাবং গুष्यশররক্তং শরণং প্রপদ্যে ভিডিওটি ভালো লাগলে লাইক করুন শেয়ার করুন আর চ্যানেলটি সাবস্ক্রাইব করে আমাদের পাশে থাকুন